शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमं वक्रं तुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाख्यं गजवक्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठविकटमेव च सप्तमं विघ्नं राजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशे गजाननं द्वादशे तानि नामानि त्रिसन्ध्यां च पठे नर न च विघ्नं भयं तस्यं सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान्